दशकं 50 वत्सासुरबकासुरयोः वधः ऐसबलमुरारे रागं तरलमधुकृद्वृन्दे बृन्दावने तमनोहरे तरलमधुकृद्वृन्दे बृन्दावने तमनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसको देव श्रीमन्विचेरितधारयन् हलधरसको देव श्रीमन्विचेरितधारयन् गवलमुरळीवेत्रं नेत्राभिरामतनुद्युतिः गवलमुरळीवेत्रं नेत्राभिरामतनुद्युतिः तरलमधुकृद्वृन्दे वृन्दावने तमनोहरे पशुपशिशुभिः साकं वत्सानुपालनलोलुपः हलधरसको देव श्रीमन्विचेरितधारयन् गवलमुरळीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगतीरक्षं लक्ष्मीकराम्बुजलालितं विहितजगतीरक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं बृन्दावने त्वयि पावने ददति चरणद्वन्द्वं बृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणीगोत्र क्षेत्रादिकं कमलापते सलिलधरणीगोत्र क्षेत्रादिकं कमलापते विहितजगतीरक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं बृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणीगोत्र क्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरळीनादः सञ्चारयन् खलु वात्सकं ललितमुरळीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षदाः क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः विलपदुलभे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरळीनादः सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वत्साकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रतीक्षम् उदीक्षितं किमपि वलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितं तमतचरणे बिभ्रत् बिभ्रामयन् मुहुरुच्चकैः तमतचरणे बिभ्रत् बिभ्रामयन् मुहुरुच्चकैः कुहचन महावृक्षे शिक्षेपित क्षतजीवितं कुहचन महावृक्षे चिक्षेपित क्षतजीवितं रभसविलसत्पुच्छं विच्छायतोऽस्य विलोकयन् किमपि वलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितं तमतचरणे बिभ्रत् बिभ्रामयन् मुहुरुच्चकैः
कुहचन महावृक्षे चिक्षेपितच्छतजीवितं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्ण क्षोणीरुहक्षतकानने निपतनजवक्षुण्ण क्षोणीरुहक्षतकानने दिवि परिमिलद्बृन्दा बृन्दारकाः कुसुमोत्करैः दिव्य परिमिलद्बृन्दा बृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तथा हरे शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजवक्षुण्ण क्षोणीरुहक्षतकानने दिवि परिमिलद्बृन्दा बृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् वर्षन्ति नाम तदा हरे सुरभिलतमामूर्धनि ऊर्ध्वं कुतः कुसुमावली सुरभिलतमामूर्धनि ऊर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सखेलमुदैरयः निपतति तवेत्युक्तो बालैः सखेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरस्सोऽयं नूनं समेति शनैरिति कुसुमनिकरस्सोऽयं नूनं समेति शनैरिति सुरभिलतमामूर्धनि ऊर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सखेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरस्सोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयो भूयस्तरे परुषातपे क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षाम् आसुर्बकं खलु विस्मृतं चलितगरुतं प्रेक्षाम् आसुर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिव परं क्षितिधरगरुच्छेदे कैलासशैलमिवापरं क्वचन दिवसे भूयो भूयस्तरे परुषातपे तपनतनया पातः पातुं गता भवदादयः चलितगरुतं प्रेक्षाम् आसुर्बकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिधृतः पिबति सलिलं गोपव्राते भवन्तमभिधृतः सखिलनिखिलन्नग्निप्रख्यं पुनर्धृतम् उद्वमन् सखिलनिखिलन्नग्निप्रख्यं पुनर्धृतम् उद्वमन् दलयितुमगात्रोट्याः कोट्या तदा शुभवान् विभो दलयितुमगात्रोट्याः कोट्या तदा शुभवान् विभो कलजनभिदा कञ्चुः चञ्चु प्रगृह्य ददारतं कलजनभिदा सञ्चुः चञ्चु प्रगृह्य ददारतं पिबति सलिलं गोपव्राते भवन्तमभिधृतः सकिलनिखिलन्नग्निप्रख्यं पुनर्धृतम् उद्वमन् दलयितुमगात्रोट्याः कोट्या ददाशु भवान् विभो कलजनभिदा कञ्चुः चञ्चु प्रगृह्य दधारतं सपति सहजां सन्द्रष्टुं वा मृतां खलु पूतनां
सपदि सहजां सन्द्रष्टुं वामृतां खलु पूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् भगे सुमनोगणे शमननिलयं याते तस्मिन् भगे सुमनोगणे किरति सुमनो बृन्दं बृन्दावनात् गृहमय्यताः किरति सुमनो बृन्दं बृन्दावनात् गृहमय्यताः सपदि सहजां सन्द्रष्टुं वामृतां खलु पूतनाम् अनुजमगमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् भगे सुमनोगणे किरति सुमनो बृन्दं बृन्दावनात् गृहमय्यताः ललितमुरलीनादं दूरान्निशम्य वधूजनैः ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारात् आरूढमोदमुदीक्षितः त्वरितमुपगम्यारात् आरूढमोदमुदीक्षितः जनितजननीनन्दानन्दः समीरणमन्दिर जनितजननीनन्दानन्दः समीरणमन्दिर प्रथितवसते शौरे दूरीकुरुष्व ममामयान् प्रथितवसते शौरे दूरीकुरुष्व ममामयान् ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्यारात् आरूढमोदमुदीक्षितः जनितजननीनन्दानन्दः समीरणमन्दिर प्रथितवसते शौरे दूरीकुरुष्व ममामयान् श्रीहरये नमः।